ఓం శ్రీ మహాగణాధిపత్యే నమ శ్రీ గురుభ్యో నమ నమః శ్రీ లక్ష్మీ కవచం ఇది ఎంతో అద్భుతమైనది మహిమాన్వితమైనది నియమానుసారంగా ఈ లక్ష్మీ కవచాన్ని శ్రద్ధతో భక్తితో పఠించిన లేదా విన్న తీరని కోరిక అంటూ ఉండదు సంతాన భాగ్యం కలిగిస్తుంది ఆయుర ఆరోగ్యాలను సంపదను ఆ తల్లి ఇస్తుందని పెద్దలు చెప్తారు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ లక్ష్మీ కవచం లక్ష్మీ మీ జాగ్రత్త పాతు కమలా పాతు పృష్ట నారాయణే सर्वाङ्गी श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु योगमाया कौमारी चक्रणी तथा जयधात्री धनधात्री शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणादेवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कट कवचस्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिशुलोकेषु कीर्तिकम् भूजपत्रे समालिख्या रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवे धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन् नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुया श्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिम् सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चरणमध्यतः पठनाद्धारणाद्यस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ सर्वान् कामान् अवाप्नोति सर्वबन्धाद्विमुच्यते मृतवत्सा जीववत्सा, त्रिमासं श्रवणं यदि रोगादिरोगाद्विमुच्येता पठनान् समध्यतः लिखित्वा भूज्यपत्रे च अथवा ताडपत्रके स्थापये नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान्न तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेना सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् इति श्रीलक्ष्मीकवचम् सर्वं शीक्ष्णार्पणमस्ति